नमः हरि ओं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये ओं गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदः आनस्मन्नोदभिषेदसादनं प्रणो देवी सरस्वती राजेभिर्वाजनेवते तेनामुविप्रजवदो श्रीमहागणाधिपतये नमः महासरस्वत्यै नमः आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनेभ्यश्च राहवे केतवे नमः आदित्यादिनवानां ग्रहाणां देवताभ्यो नमः हरिः ओं बुद्धेभ्यः पातु ज्योतिमानुद्धिभ्यः देहेभ्यः जातवेदो अपमन्त्रधर्ममावसो विसमयमावः जीवनं च दिशो दिशः चाचन्द्रवर्तिसंयुक्तं वर्णेन योजितं मया गृहाणमङ्गलं दीपं त्रैलोक्यदिविरापहं पद्यादीपं प्रयच्छामि देवाय परमात्मने स्थाहिमान्दोरा दिव्यज्योतिर्नमोऽस्तुते दिव्यज्योतिर्नमोऽस्तुते दीपदेवताभ्यो नमः अक्षतानि समर्पयामि दीपस्थले पुष्पाणि निक्षिप्य नमस्कारान् समर्पयामि आगमार्थं तु देवानां गमनार्थं तु रक्षसां कंठानादं करोमि अमर सर गंట తీసుకోండి గంట आगमार्थं तु देवानां गमनार्थं तु रक्षसां कंठानादं करोमि देवाराधन कर्मणे अपवित्रपवित्रो सर्वावस्थाङ्गदेवा यस्मरे पुण्डरीकाक्षं सबाह्याभ्यन्तरस्मै पुण्डरीकाक्षाय नमः हस्तौ प्रक्षाल्य पुण्डरीकाक्षाय नमः हस्तौ प्रक्षाल्य आगम्यां केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः लोकजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उद्दिशन्तो गौतमजाः ये देवं भारकाः ये तेषामवदनः ब्रह्मकर्म समारभे ओं भोः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तस्मिन् ऐं भगो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमाभ्योज्योतिरसोमतं ब्रह्मभोर्भवस्वरं भगवद्विज्ञेय भगवत्कैतर्यार्थं शुभे सोमने मुहूर्ते श्रीमहाविष्णुः प्रज्ञेयः प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयप्रार्थे श्वेतवराकल्पे वैवस्वतमन्वन्तरे कलियुगे ब्रह्मवादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे भागवत्सन्निधोः श्रीदेवी भोचर्मदेवता पादसन्निधो भगवत्सन्निधो वर्तमानव्यवहारिकचन्द्रमानेन श्री प्लवनाम संवत्सरे दक्षिणायने प्लवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतुः आषाढमासे ग्रीष्मऋतुः आषाढमासे अमर अमर ग्लास ग्रीष्मऋतुः आषाढमासे कृष्णपक्षे चतुर्थ्यां वासरः वासरस्तु सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं विशेषणविशिष्टायां स्मृतोऽस्ति मां गोत्रस्य नामधेयस्यः गोत्रस्य नामधेयस्य सूर्यकुलगोत्रोद्भवाय पंचशिवरामकृष्णप्रसाद नामधेयस्य
शिवरामकृष्णप्रसादनामधेयस्य नक्षत्रः रेवती नक्षत्रप्रकारेण मीनराशिप्रकारेण समस्तग्रहदेवता अत्यन्त आनुकूल्यताफलासिद्ध्यर्थं प्रत्येकं यजमानस्य सह कुटुम्बानां क्षेमस्थैर्यविजयभयाजैश्वर्याभिवृद्ध्यर्थम् इष्टकाम्याथ मनोवंशाफलसिद्ध्यर्थं प्रत्येकं यजमानस्य जातकगोचारप्रकारेण पदग्रहस्य अत्यन्त आनुकूल्यताफलासिद्धिद्वारा शीघ्रमेव कल्याणप्राप्त्यर्थम् उन्नत उद्योगप्राप्त्यर्थं यजमानस्य मनोवंशाफलसिद्ध्यर्थं मनोभीष्टसिद्ध्यर्थं बुधग्रहस्य अत्यन्त आनुकूल्यताफलसिद्ध्यर्थं बुधग्रहस्य बुद्धिस्य बुधग्रहस्य प्रीत्यर्थे अथ जप तर्पण अभिषेक अर्चन होमार्थे सर्वमन्त्राधिकारसिद्ध्यर्थम् आचार्याभिवृद्धिवर्णसमये प्रथमतः श्रीमन्महागणपतिदेवता अत्यन्त अनुकूलिताफलसिद्ध्यर्थं महागणपतिदेवता आराधनं करिष्ये महागणपतिदेवता आराधनं करिष्ये तदङ्गकलशाराधनं करिष्ये कलशे अलङ्कृतः ओम द्रविणोदारवणसहस्रस्य द्रविणोदारस्य द्रविणोदा भैरवते द्रविणोदारासते दीर्घमायुः द्रविणोदा भैरवते द्रविणोदारासते दीर्घमायुः द्रविणोदारासते दीर्घमायुः अलङ्कृतः అంటే వస్తుంది చూడమా అమ్మన్నాడు तदंग कलशाराधनं करिष्ये आकलसे गन्धं निक्षिप्यः आकलसे गन्धं निक्षिप्यः आकलसे गन्धं निक्षिप्यः अक्षतान् निक्षिप्य अक्षतान् निक्षिप्य पुष्पान् निक्षिप्य पुष्पान् निक्षिप्य हरिद्राचोदमिति कुङ्कुमान् निक्षिप्य हरिद्राचोदमिति कुङ्कुमान् निक्षिप्य कलशस्योपरि हस्तौ निधायावं कलशस्य मुखे विष्णुकण्ठे रुद्रसमासितः मूले तत्र सुब्रह्मा मध्ये मातृगणासितः कक्षौ सागरः सर्वे सप्तदीपावसुन्धरा ऋग्वेद यजुर्वेद सामवेद अथर्वणङ्गैः सर्वे कलशां समासिताः आकलसे एषधावते पवित्रे परिषिञ्चते भुक्तेषु वर्धते आपो वा इदकं सर्वं विश्वा भूतान्यापप्राणावा आभवस्व आपन्नमापो सम्राडाप विराडाप स्वराडाप शब्दाविश्यापो ज्योतिर्विश्यापो यजोविश्यापो सत्यमाप सर्वा देवता आपो भूर्भुवस्वराप ॐ गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कलशोदकेन एवं सम्प्रोक्ष्य कलशोदकेन आत्मानं सम्प्रोक्ष्य कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य कलशोदकेन स्थलानि सम्प्रोक्ष्य स्थलानि सम्प्रोक्ष्य वीडियो सूर्यकुलगोत्रं बच्चु शिवरामकृष्ण प्रसाद रेवती नक्षत्रं शीघ्रमेव कल्याणप्राप्त्यर्थम् उन्नत उद्योगप्राप्त्यर्थं मनोभीष्टसिद्ध्यर्थं मनोगोत्रकथनचडु अहम् अनन्तरे श्रीमन्महागणपतिदेवताभ्यो नमः ॐ गणानान्त्वा गणपतिगं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोदभिषेदसादनं एकदन्तं च दरहस्तं वासमङ्कुशधारिणं वदं च वरदं हस्ते दुर्गाणं मोषकध्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगद्धारणमच्युतम् आविर्भवतं शिष्यादो प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो गणपतये नमो गणपतये नमः प्रपदपतये नमस्ते हस्तं भोतराय एकदन्ताय विघ्नविनाशने सुरजराय श्रीवरदमूर्तये नमः श्रीमन्महागणपतिदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि सहस्रशीर्षं आवाहनं सहस्रशीर्षः पुरुषः सहस्रपादो भौमं सुधावृत्वा आद्यतिष्ठदशाङ्गुलं महागणपतिदेवताभ्यो नमः आवाहयामि आवाहनं समर्पयामि पुरुष एवेदकं सर्वं यद्भवतं यस्य भव्यं उदामृतस्येषानः यदन्नेनातिरोहदे अवरत्नसिंहासनाधिपतेः अक्षतान् समर्पयामि श्रीमन्महागणपतये नमः कार्यम् एतावानस्य महिमा अतो ध्यायामिश्च पुरुषः पादोऽशिवा भूतानि पादस्यापतं निवे महागणपतिदेवताभ्यो नमः पादयो समर्पयामि पुरुषः पादो देहापधात्मनः तथा वैष्णवनेत्रामद जनानन्दने हरे महागणपतिदेवताभ्यो नमः हस्तयोः अर्घ्यं समर्पयामि तन्महाद्राडजायता राजो अधिपुरुषः सजातो अत्यधिकः पश्चाद्बन्धामरः महागणपतिदेवतामुखे आचमनीयं समर्पयामि स्नानम् आपोहिष्यामजो भगस्तान भोज्य दधातन महेलना यजक्षसे
लोभस्यवतमोरदस्य भाजे देहनः उदलेरव मातरः तस्मादरङ्गमामुमोय सचियायिनद आभोजने दादिनः महागणपतिदेवताभ्यो नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं आचमनेयं समर्पयामि वस्त्रयुग्मं इमं वस्त्राणि ते वसा देहिमोदसिद्धा मन्तवो सर्गाः अपाजलमन्दतानविस्वर्तेन मित्रावर्णासच्छेदे भवानी शङ्करस्वामी देवताभ्यो नमः श्रीमन्महागणपतिदेवताभ्यो नमः वस्त्रयुग्मं समर्पयामि नववेदं परमं पवित्रं प्रजापतेः साजं पुरस्तात् आयुष्यमग्रजं कुटुम्बं विज्ञापवेदं परमसुतेजः महागणपतिदेवताभ्यो नमः ज्ञापितात्मं अक्षतां समर्पयामि महागणपतिदेवता दिव्यश्री चंदनं समर्पयामि सूर्यकलगोत्रोद्भवस्य बच्चु शिवरामकृष्ण प्रसाद नामधेयस्य रेवती नक्षत्राधराय इंद्राश्योद्धवाय जातक गोचार प्रकारेण समस्त ग्रहदेवता अत्यंत आनुकूल्यता फलसिद्ध्यर्थं प्रत्येकं यजमानस्य मनोभीष्ट सिद्ध्यर्थं शीघ्रमेव कल्याण प्राप्त्यर्थं उन्नत उद्योग प्राप्त्यर्थं महागणपति देवता अत्यंत आनुकूल्यता फलसिद्ध्यर्थं महागणपति देवता प्रीत्यर्थे कदली फलरसाभिषेकार्चनं करिष्ये महागणपतिदेवताभ्यो नमः दिव्यश्री चन्दनं समर्पयामि हरिद्राजं संयुक्तं कुङ्कुमं नमदायकं परमानन्द परमेश्वर गणाधिपनमोस्तुते हरिद्राजं कुङ्कुमानि समर्पयामि हिमासवनश्रेष्ठाधि पुष्पादिवासदाः भूता ब्रह्मपवित्रेण भूता सूर्यसदस्मतिः पुष्पं समर्पयामि सेवन्तिकाकुलचम्पकपाटलाब्जपन्नागजाति कर्वेन्द्रसालपुष्पैः बिल्वप्रवाणतुलसीदलमल्लिकाभित्वां पूजयामि जति सर्वे श्रीमन्महागणपतिदेवताभ्यो नमः ओम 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 सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः सर्वकर्णाय नमः हिरम्भाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः मूलिकवाहनाय नमः कुमारगुरवे नमः श्रीमन्महागणपतिदेवता नानाविधपरिमलपुष्पपूजार्चनं समर्पयामि धूपं महागणपतिदेवता नानाविधपरिमलपुष्पपूजार्चनं समर्पयामि महागणाधिपतये नमः नानाविधपरिमलपुष्पपूजार्चनं समर्पयामि धूपं वनस्पत्यभूतैर्दिव्यै नानागन्धैः सुशोभितः आग्नेय सर्वदेवानां धूपोऽयं प्रदीयता यत्पुरुषं यदतः अधिकाशकल्पयन् ममेन्द्रिमस्य गो भावो पूर्वपादां क्षेदे परोमात्मया कथमाभूताननदे महेत्वमन्वस्तवन्दे भयते मनसे विद्या विष्णुदेवत्वं परमस्य विश्वे यत्पुरुषं यदतः अधिकाशकल्पयन् ममेन्द्रिमस्य गो भावो पूर्वपादां क्षेदे परोमात्मया कथमाभूताननदे महेत्वमन्वस्तवन्दे भयते देवत्वं परमस्य विश्वे महागणाधिपतये नमः धूपमाघ्रापयामि महागणपति देवता महागणपति देवता धूपमाघ्रापयामि श्रीमन्महागणपति देवताभ्यो नमः प्रत्यक्ष दीपं दर्शयामि धूपदीपानन्तरं सुधा आचमनेयं समर्पयामि धूपदीपानन्तरं सुधा आचमनेयं समर्पयामि नैवेद्यं अरे हेमंत కొబ్బరికాయ కొట్టేసి పెట్టరా ओम नैवेद्यम ओम भगवो स्वः तत्सवितुर्वरेण्यं भगवो देवस्य धीमहि प्रचोदयात् दक्षिणवर्गेण परिगच्छामि अमृतसमप्रभस्तन्मते ओषधं मदकं सोमाजं आवाज्यवताभ्यो नमः महागणपतिदेवताभ्यो नमः यथाभाति नारिकेलेन कलशफलनैवेद्यं समर्पयामि नमः स्वाहा आवाहन स्वाहा आवाहन स्वाहा आवाहन स्वाहा स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिषेकं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि पुनः आचमनेयं समर्पयामि आवाहयिता अमर बयట ఈ లోపల వద్దు బయట समर्पयामि अनन्तरे ताम्बूलं चक्रमे ताम्बूलं चक्रमे प्रतिवेमेश
Saran Shekrai Muslim Banjay Sulvasasyo Yojanasa Purakshitam Sujanimashikada Maha Ganapati Devatabhyo Namah Karpuram Tamburam Samarpayami Anantare Mangala Neerajanam Neerajanam बालचंद्र गजानन वकदंड स्वर्ण हेरम श्रद्धापूर्वज षोडशैतान नामानीय पड़े चुनयादवे विवाहे चुप्रवेशे निर्गमेद संग्रामे सर्वकार्येषु विघ्नस्पृशनजायते तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् श्रीमन्महागणपति देवताभ्यो नमः वेदोक्तसुवर्ण दिव्यमन्त्रपुष्पं समर्पयामि प्रदक्षिण नमस्कारं यानि यानि पापानि निर्माणं करोति यानि यानि नश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापानां दाहि मां पूजादेवासनासरा निरासन्नासीतमेव शरणं मम तस्मात् कारुण्य भावेन रक्षरक्षमेश्वर गणनायक आत्मपरिष्कारं समर्पयामि साष्टांग नमस्कारं मनसा सादृष्ट्या मनसा वस्तुतया प्रज्ञां कराभ्यां घटनाभ्यां प्रणाम यष्टांग वचते साष्टांग नमस्कारान् समर्पयामि अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽहं वैलक्ष्यमस्य परमेश्वर गणनायक अपराध नमस्कारान् समर्पयामि महागणपति देवताभ्यो नमः चित्रमाच्छादयामि छान्द्रं पूजयामि नित्यं कीरूरायामि लाभित्रायामि आंदोलन समस्त राज्योपचार दैव्योपचार सर्वोपचार भक्षोपचार शास्त्रोपचार मंत्रोपचार मनसोपचार समस्त राज्योपचार पूजा समर्पयामि मंत्रहेनं पूजाहेनं प्रत्यहेनं गणनायक यज्ञोजितं मया देव परिपूर्णं तदस्तमे मया जन आवाहन षोडशोपचार पूजन भगवान् सर्वात्मक महागणपति देवता सुप्रीत सुप्रसन्न वर्धवन्तु एतत्परं सर्वं श्रीमन्महागणपति देवता पादुका अर्पितमस्तु सहस्रपरमादेवी जनमूलः यथाङ्कुर सर्वं प्रणासने महागणपति देवता अत्यंतानुकूलिता परासिद्धिरस्तु तथास्तु यज्ञमयं देवासान् धर्माणि प्रथमान्यासं देहनाक महिमान सतेन्द्र भोगे साक्षात् देवाः महागणपति देवता यथास्थानमुद्धापयामि योगनाथे पुनरागमनाय च స్వాములందరూ ఒకసారి వస్తే నేను వరుణ ఇచ్చేస్తాను వెళ్ళి కూర్చుందిగా ఇలా వస్తే బెస్ట్ నాకు రావడం కన్నా సరే श्रीगुरुभ्यो नमः हरि ओं नेत्राग्न्यः आग्न्यः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमदर्शनाय नरसिंहाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णब्रह्मणे श्रीकृष्ण ब्रह्मणे नमः पूर्वसंकल्पप्रकार निर्माणस्याः नक्षत्रः रेवती नक्षत्रप्रकारेण मेघराजप्रकारेण समस्तग्रहदेवताप्रकारेण बुधग्रहस्य समस्तदोषपीडा परिहारकाल सम्पूर्णैतरसिद्ध्यर्थं सकलकार्यसिद्ध्यर्थं मनोभीष्टसिद्ध्यर्थं श्रीकृष्णकल्याणप्राप्त्यर्थं उन्नत उद्योगप्राप्त्यर्थं निर्माणसमापं च मनसिद्ध्यर्थं बुधग्रहसिद्ध्यर्थं अनुकूलसफलासिद्ध्यर्थं बुधग्रहप्रीतये बुधग्रहदेवताप्रीतये अभिषेक अर्चन होमाद्य सर्वमन्त्राधिकारं सर्वमन्त्राधिकारं सिद्ध्यर्थम् आचार्यादि ऋत्विक्वर्णं करिष्ये नमो ब्रह्मण्य देवाय गोब्राह्मण हिताय च जगत्ताय कृष्णाय गोविन्दाय नमो नमः ओं नमो ब्रह्मण्य देवाय गोब्राह्मण हिताय च जगत्ताय कृष्णाय गोविन्दाय नमो नमः అబ్బాయి అమెరికాలో ఉన్నాడంటే అబ్బాయి పెళ్ళి మంచి ఉద్యోగం మంచి ఉద్యోగం
వచ్చేదాకా ఏ పూజలను నేనే నా ఆధ్వర్యంలో జరిగేలాగా. సో అబ్బాయి తరపున నేను మీకు వర్ణిస్తున్నాను. యజమానస్య బ్రాహ్మణాయ యజమానస్య మనస్సంకల్ప బ్రాహ్మణాయ గోత్రస్య నామదేవస్య గోత్రం प्रतिग्रहीते कदा చెప్పేసి యజమానస్య సూర్యకులగోత్రోద్భవాయ భక్తిశివరామకృష్ణసారనామధేయస్య రేవతి నక్షత్రకారేణ బుధగ్రహస్య అత్యంత అనుకూలితఫలాసిద్ధం బుధగ్రహస్య ప్రీతయే జప తర్పణార్థం సర్వమంత్రాదికాసిద్ధం ఆచార్య తృప్తివర్ణం ఆచార్యం త్వామహం వృణే బ్రాహ్మణాయ प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి నక్షత్రకారేణ మీనరాశిప్రకారేణ समस्तग्रहदेवतात्यन्तानुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे ब्राह्मणाय प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रप्रकारेण मीनराशिप्रकारेण बुधग्रहस्य अत्यन्तानुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रप्रकारेण मीनराशिप्रकारेण बुधग्रहस्य अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रकारेण मीनराशिप्रकारेण समस्तग्रहदेवता अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये बुधग्रहस्य जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे ब्राह्मणाय यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णप्रसादनामधेयस्य రేవతి नक्षत्रप्रकारेण मीनराशिप्रकारेण समस्तग्रहदेवतात्यन्तानुकूलितफलासिद्धं प्रत्येकं बुधग्रहस्य अत्यन्तानुकूलितफलासिद्धं बुधग्रहस्य जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णप्रसादनामधेयस्य రేవతి नक्षत्रकारेण बुधग्रहस्य अत्यन्तानुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे వెళ్ళానా స్టోర్ నేను వచ్చి సంకల్పం చేయండి గోత్రం పేరు మనం చెప్తాను. प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रप्रकारेण मीनराशिप्रकारेण समस्तबुधग्रहदेवता अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रप्रकारेण बुधग्रहस्य अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रकारेण बुधग्रहस्य अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रकारेण बुधग्रहस्य अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रकारेण मीनराशिप्रकारेण बुधग्रहस्य अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रकारेण बुधग्रहस्य अत्यन्त अनुकूलितफलासिद्धं बुधग्रहस्य प्रीतये जपतर्पणार्थम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णप्रसादनामधेयस्य రేవతి नक्षत्रप्रकारेण मीनराशिप्रकारेण समस्तग्रहदोषविहारं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे प्रतिग्रहीते यजमानस्य सूर्यकुलगोत्रोद्भवाय भक्तिशिवरामकृष्णसारनामधेयस्य రేవతి नक्षत्रप्रकारेण
अर्चन होमाद्य सर्वमंगलाचार्यं मामहमुने यमानस्यः विश्वनाथ शर्मन् परिग्रहीत यमान स्वरूपत्वाय पञ्चशिवरामकृष्णप्रसादनामधेयस्य आगमतेन श्रुतकारेण निरसकारेण मदगरितानुरूपास्ति मदगरिद्ये जपतर्पणार्थं सहायार्थम् आचार्यं त्वामहं वृणे ब्राह्मणाय गोत्रस्नामधेयस्य प्रतिग्रहीत्वाय पञ्चशिवरामकृष्णनामधेयस्य जयवतेन श्रुतकारेण मदगरितानुरूपास्ति मदगरिद्ये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे नमो ब्रह्मण्य देवाय गोब्राह्मणाय गोविन्दाय नमो नमः ब्राह्मणाय प्रतिग्रहीत्रे यजमानस्य स्वरूपत्वाय पञ्चशिवरामकृष्णनामधेयस्य बुधग्रहस्य जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे ఒకసారి ఎంత ఫోన్ చేశాను వాళ్ళిద్దరూ వదిలేసారు కదండి మళ్ళీ ఒకసారి గోత్రం పేరు చెప్తాను నేను ఆ టైం ఒకసారి పిలవండి సంకల్పం చేసుకుని వరుణ్ తీసుకున్నారా వరుణ్ తీసుకున్నారా వరుణ్ తీసుకున్నారా దండ సార్ ఇప్పుడే వచ్చారా దండ సార్ మీతో 17 ఒకసారి చూసుకుని 17 కరెక్ట్గా ఉందా లేదు ఎందుకు లెక్కేసుకున్నారా చూసుకోండి సార్ కూర్చున్నాక మళ్ళీ లెక్కేయండి नमो ब्रह्मण्य देवाय गोब्राह्मणाय कृष्णाय गोविन्दाय नमो नमः ब्राह्मणाय गोत्रस्य नामधेयस्य प्रतिग्रहीत्रे यजमानस्य सूर्यकुलगोत्रोद्भवाय पञ्चशिवरामकृष्णनामधेयस्य रेवती नक्षत्रप्रकारेण मीनराशिप्रकारेण बुधग्रहस्य अत्यन्तानुकूलितापराधिकं बुधग्रहस्य प्रीतये जपतर्पणार्थं सर्वमन्त्रादिकासिद्धम् आचार्यं त्वामहं वृणे కూర్చోండి ఒకసారి प्लवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतवो आषाढ़मासे कृष्णपक्षे चतुर्थीयां वासरः वासरस्तु सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषणविशिष्टायां सुविदितौ श्रीमान् गोत्रस्य नामधेयस्य सूर्यकुलगोत्रोद्भवाय बच्चु शिवरामकृष्णप्रसादनामधेयस्य रेवती नक्षत्रप्रकारेण मीनराशिप्रकारेण बुधग्रहस्य अत्यन्त आनुकूल्यता फलसिद्ध्यर्थं शीघ्रमेव कल्याणप्राप्त्यर्थम् उन्नत उद्योगप्राप्त्यर्थं यजमानस्य मनोभीष्टसिद्ध्यर्थं बुधग्रहस्य जप अनुष्ठान सहित तद्दशांश क्षीरतर्पणं गुडसहित क्षीरतर्पणं करिष्ये।